नमो नमः। एकः प्रश्नः, पापं किम् अस्ति, किं सुगुणः अथवा दुर्गुणः? भक्तॄणां मनसि एव निर्णयः समायाति। सत्यम् अनेके कथयिष्यन्ति पापं दुर्गुणः अस्ति। यदि दुर्गुणः अस्ति सत्यं, तर्हि पापं कुत्र एव तिष्ठति, शरीरे अथवा बहिः? शरीरे उद्भवति, परिस्थित्यनुसारं पापम् उद्भवति। यदा पापम् उद्भवति शरीरे, तदा अस्माकं बुद्धिः कदाचित् प्रदूषिता भवति। पापस्य प्रभावेण, कलियुगस्य प्रभावेण सत्यस्य यथा अवक्षयः भवति, तथैव पापस्य आगमनेन पुण्यं न्यूनी भवति। यदा पापम् अधिकं भवति, सद्गुणाः यथा मेघेन, यथा रविः सूर्यः यदा कृष्णमेघेन आच्छादितः भवति तदा न दृश्यते। कृष्णः वर्तते, मनुष्यः वर्तते, सूर्यस्य आलोकः वर्तते, मनुष्यस्य ज्ञानं वर्तते, तथापि सूर्यः यथा कृष्णमेघेन आच्छादितः भवति, तथैव मनुष्यः पापेन एव आच्छादितः भवति। तदा ज्ञानं दूरे गच्छति। न जानाति मनुष्यः किमर्थम् एकस्मिन् क्षणे अपकर्म करोति। बहु दुःखदायकम्। मनुष्यः करोति पापं न तु एव स्वकीयविचारेण अन्यैः प्रभावितो भूत्वापि। यद् भवतु नाम पापम् आत्मना भवतु अथवा प्रशिक्षितो भूत्वा भवतु, पापम् एव दूरीकरणीयम्। पापं नाशयति व्यक्तित्वं, पापात् दूरे स्थातव्यम्। देशनिर्माणाय पापात् दूरे एव स्थातव्यम् इति कथयित्वा अहं विररामि। नमो नमः।